विधेये प्रयोगः भवति। भाषाशिक्षणे, इतिहासशिक्षणे, व्याकरणशिक्षणे, काव्यशिक्षणे। अत्यंत सरलः प्रश्नः एव अस्ति। आगमनविधेः प्रयोगः कस्मिन् क्षेत्रे भवति इति। आगमनविधेः अन्य एकं नाम अहं पूर्वमेव उक्तवान्। आगमनविधिः इत्युक्ते आरोहपद्धति अथवा आरोहविधि। आरोहपद्धत्याः प्रयोगं कस्मिन् क्षेत्रे भवति? भाषाशिक्षणे अथवा इतिहासशिक्षणे, व्याकरणशिक्षणे, काव्यशिक्षणे। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। आगमनपद्धत्याः प्रयोगः भवति व्याकरणशिक्षणे एव। व्याकरणशिक्षणे एव आरोह अवरोह पद्धत्याः प्रयोगं भवति, तथैव आगमनविधेः अपि प्रयोगं तस्मिन् क्षेत्रे भवति। यतो हि आरोहपद्धत्याः एव अन्य नाम अस्ति आगमनपद्धतिः एव। अतः समीचीनम् उत्तरमस्ति व्याकरणशिक्षणे। व्याकरणशिक्षणे पद्धतिद्वयं प्रचलति। एकमस्ति आगमनविधिः, अन्यमेकं निगमनविधिः। अर्थात् आरोहपद्धतिः, अवरोहपद्धतिः। अतः भवन्तः अत्र वक्तुं शक्नुवन्ति एव सम्यक् उत्तरं भवति व्याकरणशिक्षणे इति। परवर्ती प्रश्नं पश्यामः। मूल्याङ्कनं कतिविधं? प्रश्नमस्ति मूल्याङ्कनं कतिविधं? त्रिविधम्, एकविधं, द्विविधं, चतुर्विधं। मूल्याङ्कनं कतिविधं? त्रिविधम्, एकविधं, द्विविधं, चतुर्विधम्। अत्र समीचीनम् उत्तरं भवति मूल्याङ्कनं द्विविधं भवति। यथा आन्तरिकमूल्याङ्कनं, बाह्यमूल्याङ्कनं। मूल्याङ्कनविषये अपि अहं स्वतन्त्रं वीडियो निर्मितवान्। भवन्तः तद् न दृष्टवन्तः, ऐ बटन् मध्ये लिङ्क् अस्ति, तत्र गत्वा द्रष्टुम् अर्हन्ति एव। प्रश्नः भवति एव मूल्याङ्कनं कतिविधम् इति। वक्तुं शक्नुमः एव मूल्याङ्कनं द्विविधम्, आन्तरिकमूल्याङ्कनं, बाह्यमूल्याङ्कनं एवं प्रकारेण भवति। परवर्ती प्रश्नं पश्यामः। परम्परागतसहायकोपकरणम् अस्ति दूरदर्शनं, श्यामपट्टः, मानचित्रम्, आकाशवाणी। अत्र शिक्षणसहायकसामग्रीणां विषये एव प्रश्नः अस्ति। शिक्षणसहायक ये सामग्र्यः सन्ति तेषां सन्दर्भे अस्ति। परम्परागतसहायकोपकरणम् एतेषु कः भवति? दूरदर्शनम् अथवा श्यामपट्टः, मानचित्रम्, आकाशवाणी। सम्यक् उत्तरम् अत्र भवति श्यामपट्टः एव। यतोहि पूर्वमेव परम्पराक्षेत्रे दूरदर्शनं, मानचित्रम्, आकाशवाणी न आसीत् एव। पूर्वमेव सहायक उपकरणं रूपेण नाम पुरातनकाले अपि श्यामपट्टः एव आसीत्। अतः अत्र समीचीनम् उत्तरं भवति श्यामपट्टः इति। श्यामपट्टेन एव पुराकालतः इदानीं पर्यन्तं सर्वे सर्वत्र व्यवहरन्ति। परवर्ती प्रश्नः अस्ति। स्वविचारान् बोधगाम्यान् कर्तुं शिक्षकः किं करोति इति। विभिन्नान् प्रश्नान् पृच्छेत्, दृष्टान्ति आदिकम् अनुसरेत्, वरिष्ठछात्रैः वाचयेत्, कठिनशब्दान् अवलम्ब्य पाठयेत्। स्वस्य विचारान् बोधगाम्य कर्तुं शिक्षकः यत् चिन्तयति तत्सर्वं छात्रान् बोधयितुं शिक्षकः किं कर्तुं समर्थः भवति, किं कर्तुं शक्नोति। विभिन्नान् प्रश्नान् पृच्छेत्, छात्रान् प्रश्नान् केवलं पृच्छति। उदाहरणदृष्टान्त आदिकम् अनुसरेत्, उदाहरणानां व्यवहारं करणीयमेव। दृष्टान्तमूलक उदाहरणं, केवलं सामान्य उदाहरणं नास्ति। वरिष्ठछात्रैः वाचयेत्, वरिष्ठान् ज्येष्ठछात्रान् नाम पृच्छति वारं वारं। कठिनशब्दान् अवलम्ब्य पाठयेत्, केवलं ये कठिनशब्दाः सन्ति तान् अवलम्बनं कृत्वा पाठयति। समीचीनम् उत्तरम् अत्र भवति उदाहरणदृष्टान्ति आदिकम् अनुसरेत्। उदाहरणानां, दृष्टान्तमूलक उदाहरणानां यदि प्रयोगं करोति तर्हि छात्रः स्वविचारान् बोधगम्य कर्तुं समर्थः भवति एव। परवर्ती प्रश्नं पश्यन्तु। छात्रहितसम्पादने कस्य अधिकं महत्त्वं भवति? विद्यालयस्य, पाठ्यपुस्तकस्य, योग्यशिक्षकस्य, धनिकस्य? समीचीनम् उत्तरं प्रायः जानन्ति इति चिन्तयामि। अत्र समीचीनम् उत्तरं भवति छात्रहितसम्पादने सर्वाधिकं महत्त्वं भवति योग्यशिक्षकस्य। यदि योग्यः शिक्षकः नास्ति तर्हि विद्यालयः कीदृशः भवतु, यदि विद्यालये योग्यशिक्षकः यदि न भवति तर्हि छात्राणां प्रगतिः कदापि न सम्भवति। पाठ्यपुस्तकान्यपि कीदृशानि अपि भवन्तु, यदि योग्यशिक्षकः यदि न पाठयति सम्यक् रूपेण तर्हि तत्र छात्रस्य हितं न सम्भवति एव। तथैव धनिकः यस्य सविधे बहु धनम् अस्ति सः सर्वं प्राप्स्यति इति अपि नियमः नास्ति, सः कदापि तेनापि छात्राणां हितः भविष्यति इत्यपि नियमः नास्ति। अतः छात्राणां हितसम्पादने सर्वाधिकं महत्त्वं भवति योग्यशिक्षकस्य एव। परवर्ती प्रश्नं पश्यन्तु। विचारसम्प्रेषणे प्रमुखोपायः अस्ति दृश्यश्राव्य उपकरणानि, पुस्तकम्, उच्चैकथनं, मधुरा सरला च भाषा। अर्थात् स्वस्य विचारं सम्प्रेषणम् अर्थात् प्रेरणाय कः प्रमुखोपायः भवति? दृश्यश्रव्य उपकरणानि अथवा पुस्तकम् अथवा उच्चैक वदामः चेत् छात्राः अस्माकं विचारान् ग्रहीतुं समर्थाः भवन्ति, अथवा मधुरा सरला भाषा।
समीचीनम् उत्तरं भवति अत्र चतुर्थविकल्पः मधुरा सरला च भाषा। यदि वयं मधुराभाषां व्यवहारं कुर्मः, सरलाभाषां यदि व्यवहारं कुर्मः, तेन छात्राणां बहु उन्नतिं प्रगतिं च भवति। अतः विचारसम्प्रेषणाय प्रमुख उपायः अस्माकं भवति मधुरा सरला भाषा एव। परवर्ती प्रश्नं पश्यामः। कक्षायाम् अध्यापनसमये शिक्षकः कुत्रम् अवधानं दद्युः। यदा शिक्षकः कक्षासु पाठयति तस्मिन् काले तस्य अवधानम् अर्थात् ध्यानं कुत्र भवेत्? विषयेषु, स्वकार्येषु, मन्दबुद्धिछात्रेषु, सर्वेषु अपि छात्रेषु। सम्यक् उत्तरं यदि पश्यन्ति चेत् तत्र सर्वेषु अपि छात्रेषु। शिक्षकः तु विषयान् आधृत्य पाठयति एव, किन्तु तथापि पाठनकाले तस्य दृष्टिः सर्वदा कुत्र भवेत्? सर्वेषु छात्रेषु भवेत् एव। स्वकार्येषु यदि शिक्षकस्य चिन्तयति नहीं अहं मम कार्यं करोमि, केवलं प्रश्नफलके लिखामि, तेनापि लाभः नास्ति। केवलं मन्दबुद्धिबालकान् यदि पश्यति चेत् तेनापि लाभः नास्ति, अन्यछात्राः विशृङ्खलां कुर्वन्ति। अतः समीचीनम् उत्तरम् अत्र भवति सर्वेषु अपि छात्रेषु इति। परवर्ती प्रश्नः अस्ति छात्रः कं गुणं वीक्ष्य अध्यापकं सम्मानयति। छात्रः एकस्य शिक्षकस्य कं गुणं पश्यति, येन गुणं दृष्ट्वा, यं गुणं दृष्ट्वा शिक्षकस्य कृते अध्यापकस्य कृते अधिकाधिकसम्मानं ददाति। समयपालनं, निष्पक्षव्यवहारः, कर्तव्यनिष्ठा, सर्वदा क्रीडार्थाय प्रेरयति। प्रायतः वयं पश्यामः यः छात्रान् क्रीडनार्थं प्रेषयन्ति तान् एव अधिकाः छात्राः म्रियन्ते एव। किन्तु समीचीनम् उत्तरम् अत्र किं भवति? निष्पक्षः व्यवहारः। यदि एकः शिक्षकः उत्तमव्यवहारं करोति, सर्वैः छात्रैः साकं समानरूपेण यदि व्यवहारं करोति, तेन छात्राः तं शिक्षकम् अधिकं सम्मानयन्ति, अधिकं तेषां कृते सम्मानं ते प्रयच्छन्ति। अतः उत्तम अध्यापकस्य गुणं भवेत् एव निष्पक्षः व्यवहारः इति। परवर्ती प्रश्नं प्रति गच्छामः। कक्षायां समीचीनवातावरणं कदा निर्मितं भवति? कक्षा मध्ये उत्तमवातावरणस्य निर्माणं कदा भवति इति प्रश्नः अस्ति। यदा छात्रः शिक्षकेभ्यः बिभेति, यदा शिक्षकः सम्यक् पाठयन्ति, यदा छात्राः शान्तः भवन्ति, यदा छात्रः स्वतन्त्रः भवति। सम्यक् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। कक्षायां समीचीनवातावरणं कदा भवति? अत्र यदि पश्यामः चेत् समीचीनम् उत्तरं भवति यदा शिक्षकः सम्यक् पाठयन्ति। यदि शिक्षकः सम्यक् रूपेण यदि छात्रान् पाठयति, तेन किं भवति? कक्षा परिवेश, कक्षा वातावरणं समीचीनं भवति। सर्वे अपि तत्र तुष्णितया भवन्ति, सर्वे शिक्षकस्य वाणीमपि शृण्वन्ति एव। अतः समीचीनवातावरणनिमित्तं सम्यक् रूपेण शिक्षकस्य पाठनमेव उपयुक्तः माध्यमं भवति। परवर्ती प्रश्नः अस्ति अध्यापकः कीदृशः भवेत्? राजनीतिज्ञः, स्वार्थसम्पादकः, सामान्यकर्मचारी, ज्ञानवान्। सम्यक् उत्तरं ये जानन्ति ते वक्तुम् अर्हन्ति। अध्यापकस्य कः गुणः भवेत्? नैकेषु स्थानेषु वयं पठामः, सः ज्ञानवान् भवेत्, आदर्शवान् भवेत्, सः निष्ठावान् भवेत्, एवं प्रकारेण समयानुवर्तिता भवेत्। किन्तु अत्र प्रश्नः अस्ति अध्यापकः कीदृशः भवेत् एव। समीचीनम् उत्तरं यदि पश्यामः, अत्र समीचीनम् उत्तरं भवति अध्यापकः यः भवति सः ज्ञानवान् भवेत् एव। यदि सः ज्ञानवान् अस्ति तर्हि तेन एव तस्य बहु अधिकाधिकलाभः भवति। परवर्ती प्रश्नं पश्यन्तु। शिक्षायाः मुख्यं कार्यं किम्? उपाधिप्रदानम्, अग्रिमकक्षाप्रवेशः, चरित्रनिर्माणं, न किमपि। वयं शिक्षां किमर्थं दद्मः? अस्माकं शिक्षाप्रदानस्य मुख्यं कार्यं किम् अस्ति इति प्रश्नः भवति। अत्र समीचीनम् उत्तरं भवति चरित्रनिर्माणाय। उत्तमचरित्रनिर्माणाय भाषायाः आवश्यकता अथवा शिक्षायाः आवश्यकता अधिकं भवति। अतः सर्वदा अस्माकं ध्यानं भवेत् उत्तमचरित्रनिर्माणाय शिक्षा सर्वदा दातव्या एव। परवर्ती प्रश्नं पश्यन्तु। शिक्षायाः प्रमुख अङ्गः भवति। शिक्षायाः प्रमुख अङ्गः कः भवति एव? पाठ्यक्रमः, धनं, विद्यार्थी, विद्यालयः। अत्यन्तं महत्त्वपूर्णः प्रश्नः अस्ति। कन्फ्यूस् करोति एव। सर्वे विकल्पाः समानरूपेण एव वयं ज्ञातुं पारयामः। शिक्षायाः प्रमुख अङ्गं किं? समीचीनम् उत्तरं यदि वयं पश्यामः अत्र समीचीनम् उत्तरं भवति शिक्षायाः अङ्गद्वयं भवति। शिक्षकः, विद्यार्थी। यदि विद्यार्थी नास्ति चेत् शिक्षादानं कदापि कथञ्चित् अपि न सम्भवति। अतः शिक्षायाः प्रमुख अङ्गः भवति विद्यार्थी एव। विद्यार्थिं विना अन्यं सर्वं यदि पश्यन्तु, विद्यार्थी अस्ति, पाठ्यक्रमः नास्ति, शिक्षादानं प्रचलति एव। विद्यार्थी नास्ति, पाठ्यक्रमः अस्ति, शिक्षादानं न प्रचलति। तथैव
धनम् अस्ति किन्तु विद्यार्थी नास्ति। इदानीं यथा उत्कले वयं पश्यामः, विद्यालयाः सन्ति किन्तु विद्यार्थिनः न सन्ति, अतः समीचीनं विकल्पः भवति एव विद्यार्थी इति। शिक्षक विद्यार्थी शिक्षायाः अङ्गद्वयं भवन्ति। सः आदर्शशिक्षकः भवितुं सम्भवति यस्य धनमस्ति, शिक्षणे रुचिः अस्ति, उपाधयः सन्ति, प्रतिष्ठा सन्ति। सम्यक् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। कः आदर्शशिक्षकः भवितुं सम्भवति वा भवितुम् अर्हति एव। अत्र समीचीनम् उत्तरं भवति यस्य शिक्षणे रुचिः अस्ति, यः पाठयितुं छात्रान् अधिकाधिकम् इच्छति, यः पठितुम् अधिकाधिकम् इच्छति, तस्य एव अधिकाधिक आदर्शशिक्षकः भवितुं सः एव सम्भवति। अन्ये सर्वे तथा न सम्भवन्ति। यस्य धनमस्ति सः शिक्षकं भवितुम् अर्हति किन्तु आदर्शशिक्षकः नास्ति। यदि उपाधयः सन्ति चेत् कुत्रचित् उपाधिं तत् इदानीम् उद्योगं प्राप्तं न भवति। समाजे प्रतिष्ठा अस्ति चेत् अपि तेनापि किमपि लाभः नास्ति। यावत् पर्यन्तम् अस्माकं शिक्षणे रुचिः नास्ति तावत् पर्यन्तं सः उत्तम अध्यापकः भवितुं कदापि न सम्भवति एव। परवर्ती प्रश्नं प्रति पश्यन्तु। परवर्ती प्रश्नम्, अनुशासनहीनतायाः कारणानि कानि? एतेषु कः अनुशासनहीनतायाः कारणं भवति? दूषितसामाजिकव्यवस्था, दूषितशिक्षाव्यवस्था, हीन आर्थिकव्यवस्था, आर्थिकदशा, एतानि सर्वाणि। यदि अत्र समीचीनम् उत्तरं वयं पश्यामः, अनुशासनहीनतायाः यदि कारणं भवति तर्हि एतानि सर्वाणि एव अनुशासनहीनतायाः कारणानि भवन्ति। दूषितसामाजिकव्यवस्था भवति चेत् छात्रः तथैव तस्य परिवेशः अपि दूषितः भवति, तस्य चिन्तनशक्तिः अपि दूषिता भवति। यदि दूषितशिक्षाव्यवस्था इत्युक्ते यदि शिक्षकः सम्यक् रूपेण न पाठयति तर्हि छात्राणामपि लाभः न भवति। अतः सः अपि दूषितशिक्षाव्यवस्था अपि अनुशासनहीनतायाः कारणं भवति। यदि अर्थव्यवस्था अपि यदि सम्यक् नास्ति, यदि सः सामान्यरूपेण यदि तथा तस्य सविधे अपि धनं नास्ति, यदि सः तथैव कस्मिंश्चित् प्रैवेट् विद्यालये मध्ये पठितुं गच्छति किन्तु तत्रस्थ ये छात्राः सन्ति तेषां यथा रूपरङ्गसौन्दर्यं भवति तथैव एतस्य न दृष्ट्वा एतस्य नास्ति इति धिया अपि सः किञ्चित् भिन्नरूपेण उपवेष्टुम् इच्छति। अतः एते सर्वे एव अनुशासनहीनतायाः कारणं भवन्ति। एतानि सर्वाणि अत्र सम्यक् उत्तरं भवति। परवर्ती प्रश्नं प्रति गच्छामः। शिक्षणे वस्तुनिष्ठपरीक्षणस्य मूल्याङ्कनं सरलं भवति इति सिद्धान्तः भवते कथं रोचते? वस्तुनिष्ठपरीक्षणस्य मूल्याङ्कनं सरलं भवति, एतत् सिद्धान्तं कियत् सत्यमस्ति इति पृच्छति। असत्यं, सत्यं, अव्याप्तम्, अपर्याप्तं। यदि पश्यामः चेत् तत्र समीचीनम् उत्तरं भवति। शिक्षणे वस्तुनिष्ठपरीक्षायाः मूल्याङ्कनं सरलं भवति, एतत् सिद्धान्तः सत्यं भवति एव। मम दृष्ट्या सत्यं, सर्वेषां दृष्ट्या अपि सत्यं भवति। यतोहि वस्तुनिष्ठपरीक्षामध्ये सरलरूपेण प्रश्नान् कुर्वन्तु, सरलरूपेण अपि तस्य मूल्याङ्कनमपि भवति एव। अतः वस्तुनिष्ठपरीक्षाद्वारा मूल्याङ्कनं सरलं भवति, सत्यं भवति। परवर्ती प्रश्नः अस्ति, यदि कक्षायां कश्चित् छात्रः उत्तरं वक्तुं समर्थो न भवति तदा अध्यापकः किं कुर्यात्? स्वयम् उत्तरेत्, छात्राय शारीरिकदण्डं स्यात्, छात्रस्य अनुत्तरं कारणं ज्ञातुं यतते, अन्यान् छात्रम् उत्तरयितुम् आदिशेत्। अत्यन्तं सरलः भवति एव। छात्र उत्तरं न वदति तस्य समाधानं वयं कथं कुर्मः इति। अतः यदि छात्र उत्तरं वक्तुं न अर्हति तर्हि तस्य कारणं शिक्षकः एव भवति। अतः तत्र शिक्षकः अनुत्तरस्य कारणं ज्ञातुमेव प्रयासं करोति एव। अत्र सम्यक् उत्तरं भवति, छात्रस्य अनुत्तरं कारणं ज्ञातुं स यतते। यतेत अर्थात् प्रयासं करोति, यत्नं करोति एव। परवर्ती प्रश्नं प्रति गच्छामः। परवर्ती प्रश्नं पश्यामः। समाजे अध्यापकस्य स्थितिः कीदृशी स्यात्? समाजे एकस्य अध्यापकस्य स्थितिः कीदृशी भवेत् एव? सामान्यजनवत्, प्रशासकवत्, आदर्शपुरुषवत् अथवा नेतृत्ववत्। यदि एकस्य अध्यापकस्य स्थितिः कीदृशी भवेत् इत्युक्ते आदर्शपुरुषवत्। यदि सः एकः आदर्शव्यक्तिः अस्ति तेन एव सर्वे तस्य मार्गदर्शनं कुर्वन्ति, तस्य अनुगामी न भवन्ति, तस्य वार्तां शृण्वन्ति। किन्तु यदि शिक्षकः स्वयं यदि गुट्खा खादति, मद्यपानं करोति, कदापि सः अपि आदर्श न भवितुम् अर्हति। अतः समाजे अध्यापकस्य स्थितिः सर्वदा आदर्शपुरुषवत् एव भवेत् एव। यतोहि छात्राः तस्य अनुकरणं कुर्वन्ति, परवर्तीकाले भाविनिकाले ते अपि तथैव भविष्यन्ति। अतः सर्वदा शिक्षकः आदर्शपुरुषवत् भवेत् एव। अध्यापकस्य वास्तविकं कार्यं किं स्यात्? परीक्षासु छात्राणाम् उत्तराणां मूल्याङ्कनं, पुनश्च शिक्षकम् आक्रमणहरणं, परवर्ती प्रश्न छात्राणाम् अनुशासनहीनतायाः नियन्त्रणं, छात्रकृतप्रतिभायाः यथासाध्यं विकाससम्पादनं। तर्हि अत्र समुचितम् उत्तरं भवति
छात्रगत प्रतिभायाः यथासाध्यं विकाससम्पादनम्। अर्थात् अत्र शिक्षकस्य लक्ष्यं भवेत् अध्यापकस्य वास्तविककार्यं किं, छात्रमध्ये याः प्रतिभाः सन्ति तासां प्रतिभानां यथासाध्यं विकाससाधनम् एव अस्माकं मूलभूतलक्ष्यं भवेत्। अतः अध्यापकस्य वास्तविकं कार्यं किं, छात्रगतप्रतिभायाः यथासाध्यं विकाससम्पादनम् इति। शिक्षकेन प्रत्येकछात्रेण सह कथं व्यवहर्तव्यं, समत्वेन वैयक्तिकत्वेन मित्रवत् सम्बन्धः न स्थापनीयः। शिक्षकेन प्रत्येकछात्रेण सह कथं व्यवहारः करणीयः, प्रत्येकछात्रैः सह कथं तस्य व्यवहारः भवेत्। यदि सम्यक् उत्तरं यदि पश्यामः तर्हि मित्रवत्, सर्वदा शिक्षकः छात्रैः साकं मित्रवत् एव व्यवहारः करणीयः। येन किं भवति, छात्राः मित्रम् इति धिया संशयान् पृच्छन्ति, संशयस्य निवारणम् अपि भवति तेषां शीघ्रातिशीघ्रम्। अतः अत्र समीचीनम् उत्तरं भवति शिक्षकः प्रत्येकछात्रैः सह मित्रवत् एव व्यवहरितव्यः एव, येन छात्राणां विकासः सम्भवति। परवर्ती प्रश्नः अस्ति, भवतः मते शिक्षायाः कस्य क्षेत्रस्य समस्या सर्वत्र महत्त्वपूर्णा, प्राथमिकक्षेत्रस्य, उच्चशिक्षाक्षेत्रस्य, माध्यमिकक्षेत्रस्य, तकनीकीक्षेत्रस्य। अर्थात् अस्माकं मतानुसारं कस्मिन् क्षेत्रे अर्थात् कुत्र अधिकाधिक अस्माकं बलं भवेत् येन विकासः सम्भवति शिक्षाक्षेत्रे। अत्र समीचीनम् उत्तरं भवति प्राथमिकक्षेत्रे। प्राथमिकक्षेत्रे छात्रः यदि सम्यक् रूपेण यदि पठति तर्हि अग्रिमदिने सः उच्चक्षेत्रे अपि सम्यक् पठिष्यति, माध्यमिकस्तरे अपि सम्यक् करिष्यति, अनन्तरम् उच्चमाध्यमिके अन्यक्षेत्रे यत्र यत्र अपि सन्ति तत्रापि सः सम्यक् करिष्यति। अतः शिक्षायाः सर्वमहत्त्वपूर्ण अंशः भवति प्राथमिकक्षेत्रमेव। परवर्ती प्रश्नः अस्ति, शिक्षा अनिवार्या भवति सर्वाङ्गीण विकासाय, राष्ट्रप्रगतये, संस्कृति उत्थापनाय एतेभ्यः सर्वेभ्यः। ये चिन्तयामः सम्यक् उत्तरं, तो यत्र समीचीनम् उत्तरं भवति एतेभ्यः सर्वेभ्यः। अर्थात् छात्राणां सर्वाङ्गीण विकासाय अपि संस्कृतं आवश्यकं, राष्ट्रप्रगत्यार्थमपि संस्कृतम् आवश्यकं भवति, संस्कृति उत्थापनाय अपि संस्कृतम् अत्यन्तम् आवश्यकं भवति। अतः सम्यक् उत्तरं मध्ये यत्र भवति तर्हि तद्भवति एतेभ्यः सर्वेभ्यः। एतस्मात् सर्वेषां कारणात् एव शिक्षा अनिवार्यं भवति एव। परवर्ती प्रश्नः, का आपस्तु बुद्धिदात्री, नाम आपस्तु अर्थात् विपत्काले, का विपत्काले वरं बुद्धिदात्री भवति, समस्यायाः संशयस्य निवारणं करोति। विलासस्य, समुचितशिक्षा, मित्रमण्डली एतासु कापि न। यदि पश्यामः चेत् तत्र समीचीनम् उत्तरं भवति समुचितशिक्षा। समुचितशिक्षा एव किं भवति, आपस्तु अर्थात् विपत्काले, समस्याकाले बुद्धिदात्री भवति। समस्यामध्ये सन्ति, यदि उपयुक्तशिक्षां यदि भवान् गृहीतवान् तर्हि समस्याः समाधानम् अनुक्षणम् एव कर्तुम् अर्हति। अतः आपस्तु बुद्धिदात्री समुचितशिक्षा भवति एव। आपस्सु बुद्धिदात्री विद्या एवमपि सुभाषितं सूक्तिः अपि प्रसिद्धं वर्तते। शिक्षायाः सर्वोत्कृष्टम् उद्देश्यं किम्, अस्माकं शिक्षायाः सर्वोत्कृष्टं लक्ष्यं किं, धनोपार्जनम्, उपाधिलाभः, सुनागरिकनिर्माणं, व्यवसायनिष्ठापरवर्धनम्। यदि पश्यामः चेत् तत्र सम्यक् उत्तरं भवति शिक्षायाः सर्वोत्कृष्टम् उद्देश्यं भवति सुनागरिकनिर्माणं। यदि सम्यक् नागरिकस्य निर्माणं भवति तर्हि अग्रे बहु कार्यमपि तैः सम्भवति एव। अतः शिक्षायाः सर्वोत्कृष्टम् उद्देश्यं भवति सुनागरिकनिर्माणम् इति। परवर्ती प्रश्नं प्रति गच्छामः। पाठ्यपुस्तकेषु सर्वाधिकं मुख्यं प्रकाराः सन्ति, पाठ्यपुस्तके सर्वाधिकं मुख्यप्रकाराः सन्ति श्रव्यं, दृश्यं, दृश्यश्रव्यं, पुनश्च उपयुक्तः सर्वे। प्रश्नः अस्ति पाठ्यपुस्तके कीदृशे के विषयाः अधिकाधिकं भवन्ति एव, श्रव्यं, दृश्यं, दृश्यश्रव्यम्, उपयुक्तं सर्वे इति। यदि पश्यामः चेत् तत्र समीचीनम् उत्तरं भवति पाठ्यपुस्तके दृश्य उपकरणेन अधिकाधिकं भवन्ति, अत्र श्रव्य उपकरणे न भवन्ति एव। पाठ्यपुस्तकात् वयं किमपि श्रोतुं न पारयामः, पाठ्यपुस्तकं केवलं वयं द्रष्टुं पारयामः। अतः समीचीनम् उत्तरम् अत्र भवति पाठ्यपुस्तके सर्वाधिकं मुख्य दृश्य उपकराः सन्ति इति। परवर्ती प्रश्नं पश्यन्तु। निम्नलिखितेषु दृश्य उपकरणम् अस्ति ग्रामोफोन्, चलचित्रं, टेप् रेकॉर्डर, फ्लैश कार्डम् इति।
सम्यक् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। निम्नलिखितेषु दृश्य उपकरणस्य अन्तर्गतः भवति यत् येन केवलं वयं पश्यामः, पश्यामः चेत् तत्र समीचीनम् उत्तरं भवति फ्लैश कार्ड इति। यतोहि ग्रामोफोन् श्रव्य उपकरणम् अस्ति, चलचित्रम् उभय दृश्य श्रव्य उपकरणम् अस्ति, टेप् रेकार्डं केवलं दृश्य श्रव्य उपकरणम् अस्ति। अतः सम्यक् उत्तरम् अत्र भवति फ्लैश कार्ड। फ्लैश कार्ड द्वारा वयं केवलं द्रष्टुं पारयामः, न तु वाक्यं, न तु श्रोतुं, केवलं द्रष्टुं पारयामः। परवर्ती प्रश्नः अस्ति, शिक्षणे दृश्यसाधनानां सम्भवः भवति, शिक्षणेन सह विद्यालयेन सह ज्ञानेन्द्रियेण सह कोऽपि न। समुचितम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। शिक्षणे दृश्यसाधनानां सम्बन्धः केन सह भवति? यदि चर्चां कुर्मः अत्र समीचीनम् उत्तरं भवति ज्ञानेन्द्रियेण सह। शिक्षणे दृश्यसाधनानां सम्बन्धः ज्ञानेन्द्रियेण सह एव अधिकाधिकः भवति। परवर्ती प्रश्नः अस्ति, प्रारम्भिकस्तरस्य छात्रः मुख्यरूपेण किं पठनम् इच्छन्ति? नाटकम्, उपन्यासं, समाचारपत्रं, कथाः इति। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। प्राथमिकस्तरे अर्थात् प्रारम्भिकस्तरे वयमपि यदा आसन् तस्मिन् काले वयम् अधिकाधिक कथाः श्रोतुमेव इच्छुकाः आसन्। तथैव प्राथमिकस्तरस्य ये केऽपि छात्राः सन्ति ते सर्वे एव कथां श्रोतुमेव इच्छन्ति। परवर्ती प्रश्नः अस्ति, संस्कृतभाषायां मूल्याङ्कनस्य महत्त्वम् अस्ति। छात्राणां प्रगतेः ज्ञानम्, उद्देश्यानां प्राप्तिसहायका, व्यक्तिगतमार्गदर्शने सहायका अथवा सर्वे। मूल्याङ्कनस्य महत्त्वं कस्मिन् क्षेत्रे अधिकाधिकं भवति इति चिन्तयामः चेत् सम्यक् उत्तरम् अत्र भवति उपयुक्त सर्वे एव। छात्राणां प्रगतिनिमित्तं ज्ञानस्य आवश्यकमस्ति, उद्देश्यप्राप्तिनिमित्तमपि किं संस्कृतभाषा सहायकी भवति एव। परवर्ती व्यक्तिगतमार्गदर्शनमपि सहायकं भवति, अतः अत्र समीचीनम् उत्तरं भवति सर्वे इति। परवर्ती प्रश्नः अस्ति, वर्तमानसमये संस्कृतपरीक्षा आयोजिता भवन्ति वस्तुनिष्ठरूपे, मौखिकरूपे, निबन्धात्मकरूपे, सर्वे। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। सम्प्रति कीदृशाः परीक्षाः प्रचलन्ति इत्युक्ते वस्तुनिष्ठपरीक्षा भवन्ति एव, मौखिकपरीक्षाः अपि भवन्ति, निबन्धात्मक इण्टर्व्यू भवति मौखिकपरीक्षा, परवर्तीकाले निबन्धात्मकपरीक्षा तदपि प्रचलति अर्थात् रचनालेखनम्। अतः सम्यक् उत्तरम् अत्र भवति सर्वे इति। परवर्ती प्रश्नं पश्यन्तु, अन्तिमं प्रश्नं भवति, संस्कृतशिक्षणस्य प्रमुखम् उद्देश्यम् अस्ति रक्षात्मकं, ज्ञानात्मकं, सृजनात्मकम्, उपयुक्ते सर्वे इति। यदि पश्यामः चेत् संस्कृतशिक्षणस्य प्रमुख उद्देश्यं द्वयं भवति। एकम् अस्ति प्रारम्भिकसमये एकमेव अस्ति एव ज्ञानात्मकम् इति। शिक्षणस्य उद्देश्यत्रयं भवति ज्ञानात्मकं, भावात्मकं, मनोगत्यात्मकम्। अत्र सम्यक् उत्तरं भवति संस्कृतशिक्षणस्य प्रमुख उद्देश्यं भवति ज्ञानात्मकम् इति। मित्राणि, एते एव केचन अत्यन्तं महत्त्वपूर्णप्रश्नाः आसन्, येषां सन्दर्भे वयम् अद्य अत्र चर्चां कृतवन्तः। पुनः मिलामः आगामि सत्रे इतोपि अन्यान् अधिकाधिकप्रश्नान् नीत्वा तत्र इतोपि आलोचनां कुर्मः, यथा परीक्षासु अस्माकं सफलतां सम्भवति। तावत्पर्यन्तं विरमामि। जयतु भारतं, वदतु संस्कृतं, वन्दे मातरं। धन्यवादः मित्राणि, नमस्कारः।